श्रीहरिद्रागणेशकवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटीदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदा आलापैर्यत्रायुर्व्ययतामियात्। श्री एकाक्षर गणपति कवचम् गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे
दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययोऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यगृहान् दारान् पुत्रान् पौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षाण्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवद् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटीदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः
य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदा आलापैर्यत्रायुर्व्ययतामियात् गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुती मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययोऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यगृहान् दारान् पुत्रान् पौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षाण्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं
सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटीदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदा आलापैर्यत्रायुर्व्ययतामियात् गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुती मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः
नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययोऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यगृहान् दारान् पुत्रान् पौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षाण्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु
विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटीदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदा आलापैर्यत्रायुर्व्ययतामियात् गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुती मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययोऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यगृहान् दारान् पुत्रान् पौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः
सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षाण्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटीदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदा आलापैर्यत्रायुर्व्ययतामियात् गणेशो मे शिरः पातु
फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुती मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययोऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यगृहान् दारान् पुत्रान् पौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षाण्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्
अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं। ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदा आलापैर्यत्रायुर्व्ययतामियात्। इति श्रीविश्वसारतन्त्रे हरिद्रागणेशकवचं सम्पूर्णम्।